अष्टमीकक्ष्यायाः रुचिरा इति संस्कृतपाठ्यपुस्तकस्य अनुशिक्षणे भवतां स्वागतम्। अद्य वयं त्रयोदशपाठं पठामः। पाठस्य नाम अस्ति हिमालयः इति। अधुना पाठपरिचयं पश्यामः। हिमालयः इति पाठः महाकविकालिदासद्वारा विरचितात् कुमारसम्भवम् इति महाकाव्यस्य प्रथमसर्गात् सङ्गृहीतः अस्ति। एतेषु श्लोकेषु हिमालयस्य प्राकृतिकसुषमायाः वर्णनं वर्तते। अस्मिन् पाठे 5 पद्यानि सन्ति। अधुना एतानि पद्यानि गायामः। अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः। पूर्वापरौ तोयनिधिवगाह्य स्थितः पृथिव्या इव मानदण्डः। अनन्तरत्नप्रभवस्य यस्य हिमं न सौभाग्यविलोपि जातम्। एको हि दोषो गुणसन्निपाते निमज्जतीन्दोः किरणेष्विवाङ्कः। आमेखलं सञ्चरतां घनानां छायामधः सानुगतां निषेव्य। उद्वेजिता वृष्टिभिराश्रयन्ते शृङ्गाणि यस्या तपवन्ति सिद्धाः। कपोलकण्डोः करिभिर्विनेतुं विघटितानां सरलद्रुमाणाम्। यत्र श्रुतक्षीरतया प्रसूतः सानूनिगन्धः सुरभीकरोति। दिवाकराद्रक्षतियो गुहासु लीनं दिवाभीतमिवान्धकारम्। क्षुद्रेऽपि नूनं शरणं प्रपन्ने मम त्वमुच्चैः शिरसां सतीव। अधुना प्रत्येकं पद्यस्य विवरणं कुर्मः। प्रथमं पद्यं पश्यन्तु। अस्त्युत्तरस्यां दिशि देवतात्मा हिमालयो नाम नगाधिराजः। पूर्वापरौ तोयनिधिवगाह्य स्थितः पृथिव्या इव मानदण्डः। आदौ पदच्छेदं कुर्मः। अस्ति उत्तरस्यां दिशि देवतात्मा हिमालयः नाम नग अधिराजः। पूर्व अपरौ तोयनिधि वगाह्य स्थितः पृथिव्याः इव मानदण्डः। इदानीम्
अन्वयं कुर्मः। उत्तरस्यां दिशि हिमालयः नाम देवतात्मा नगाधिराजः पूर्वापरौ तोयनिधि वगाह्य पृथिव्याः मानदण्डः इव स्थितः अस्ति। अधुना अस्य पद्यस्य शब्दार्थान् पश्यामः। उत्तरस्याम् इत्यत्र उत्तरा इति आकारान्तस्त्रीलिङ्गशब्दः सप्तमी विभक्तेः एकवचनम् अस्ति, अर्थात् उत्तरदिशायाम्। दिशि इत्यत्र दिश् इति शकारान्तस्त्रीलिङ्गशब्दः सप्तमी विभक्तेः एकवचनम् अस्ति, दिशायाम् इत्यर्थः। हिमालयः इत्यत्र हिमालय इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, हिमालयपर्वतः इत्यर्थः। नाम इत्यत्र नामन् इति नकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, नामकः इत्यर्थः। देवतात्मा इत्यत्र देवतात्मन् इति नकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, देवरूपः इत्यर्थः। नगाधिराजः इत्यत्र नगाधिराज इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तेः एकवचनम् अस्ति, पर्वतराजः इत्यर्थः। पूर्वापरौ इत्यत्र पूर्वापर इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तेः द्विवचनम् अस्ति, उभयतः इत्यर्थः। तोयनिधि इत्यत्र तोयनिधि इति इकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तेः द्विवचनम् अस्ति, समुद्रौ इत्यर्थः। वगाह्य इत्यत्र अव उपसर्गः गाः धातोः ल्यप्रत्ययः अस्ति। एतत् अव्ययपदम् अस्ति, अर्थात् निमग्नः भूत्वा। पृथिव्याः इत्यत्र पृथिवी इति ईकारान्तस्त्रीलिङ्गशब्दः षष्ठी विभक्तिः एकवचनम् अस्ति, भूम्याः इत्यर्थः। मानदण्डः इत्यत्र मानदण्ड इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनं वर्तते, अर्थात् मापनदण्डः। इव इति अव्ययपदम् अस्ति, अर्थात् सदृशः। स्थितः इत्यत्र स्था इति धातुः क्त इति प्रत्ययः स्थित इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अवस्थितः अथवा स्थितवान् इत्यर्थः। अस्ति इति अस् धातोः लट्लकारस्य प्रथमपुरुषस्य एकवचनम् अस्ति, वर्तते इत्यर्थः। इदानीम् अस्य पद्यस्य भावार्थं जानीमः। अस्ति अर्थात् वर्तते। कः अस्ति? नगाधिराजः अस्ति। किं नाम नगाधिराजः अस्ति? हिमालयः नाम नगाधिराजः अस्ति। कीदृशः हिमालयः नाम नगाधिराजः अस्ति? देवतात्मा हिमालयः नाम नगाधिराजः अस्ति। देवतात्मा हिमालयः नाम नगाधिराजः कुत्र अस्ति? देवतात्मा हिमालयः नाम नगाधिराजः उत्तरस्यां दिशि अस्ति। स्थितः अस्ति अर्थात् स्थितवान् अस्ति। कः स्थितः अस्ति? नगाधिराजः स्थितः अस्ति। नगाधिराजः कथम् इव स्थितः अस्ति? नगाधिराजः मानदण्डः इव स्थितः अस्ति। किं कृत्वा नगाधिराजः मानदण्डः इव
स्थितः अस्ति। वगाह्य नगाधिराजः मानदण्डः इव स्थितः अस्ति। कौ वगाह्य नगाधिराजः मानदण्डः इव स्थितः अस्ति? पूर्वापरौ तोयनिधि अर्थात् समुद्रौ वगाह्य नगाधिराजः मानदण्डः इव स्थितः अस्ति। पूर्वापरौ तोयनिधि वगाह्य नगाधिराजः कस्याः मानदण्डः इव स्थितः अस्ति? पूर्वापरौ तोयनिधि वगाह्य नगाधिराजः पृथिव्याः मानदण्डः इव स्थितः अस्ति। अधुना पद्यस्य भावम् अवगच्छामः। उत्तरदिशायां देवानाम् आत्मरूपः हिमालयः नाम पर्वतराजः अस्ति। सः पर्वतराजः पूर्वदिशायां पश्चिमदिशायां च विद्यमानयोः समुद्रयोः अर्थात् बङ्गाल-अरबसागरः च इत्यनयोः मध्ये निमग्नः भूत्वा पृथिव्याः मापदण्डः इव स्थितः अस्ति। अधुना पद्यस्य हिन्द्यर्थं जानीमः। देवताओं की आत्मा स्वरूप पर्वतराज हिमालय उत्तर दिशा में पूर्व और पश्चिम दिशाओं के समुद्रों में निमग्न होकर धरती के मानदंड की तरह स्थित है। इदानीं पद्यस्य आंग्लार्थं पश्यामः। There is in the northern direction the supreme lord of mountains, possessed of divine nature by name Himalaya, who having plunged into the eastern and other oceans stands as if he is a measuring rod of the earth. अधुना अग्रिमं पद्यं पठामः। अनन्तरत्न प्रभवस्य यस्य हिमं न सौभाग्यविलोपि जातम् एको हि दोषो गुणसन्निपाते निमज्जतीन्दोः किरणेष्विवाङ्कः। इदानीम् अस्य पदच्छेदं पश्यामः। अनन्तरत्नप्रभवस्य यस्य हिमं न सौभाग्यविलोपि जातम् एकः हि दोषः गुणसत्निपाते निमज्जति इन्दोः किरणेषु इव अङ्कः। अधुना अस्य पद्यस्य अन्वयं कुर्मः। अनन्तरत्नप्रभवस्य यस्य हिमं सौभाग्यविलोपि न जातम् एकः दोषः हि गुणसन्निपाते इन्दोः अङ्कः किरणेषु इव निमज्जति। अधुना शब्दार्थान् पश्यन्तु। अनन्तरत्नप्रभवस्य इत्यत्र अनन्तरत्नप्रभव इति अकारान्तपुल्लिङ्गशब्दः षष्ठीविभक्तिः एकवचनम् अस्ति। अनन्तरत्नानाम् उत्पादकस्य इत्यर्थः। यस्य इत्यत्र यद् इति दकारान्तपुल्लिङ्गशब्दः षष्ठीविभक्तिः एकवचनम् अस्ति, अर्थात् हिमालयस्य। हिमम् इत्यत्र हिम इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् तुषारः। सौभाग्यविलोपि इत्यत्र सौभाग्यविलोपिन् इति नकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तेः एकवचनं वर्तते, अर्थात् सौन्दर्यस्य नाशकः। न इति निषेधार्थबोधकम् अव्ययपदं न हि
इत्यर्थः। जातम् इत्यत्र जन् इति धातुः क्त प्रत्ययः जात इति अकारान्तनपुंसकलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। अभवत् इत्यर्थः। एकः इत्यत्र एक इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति, अर्थात् एकः एव। दोषः इत्यत्र दोष इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तेः एकवचनं वर्तते। अवगुणः इत्यर्थः। हि इति निश्चयार्थबोधकम् अव्ययपदम् अस्ति, अर्थात् एव। गुणसन्निपाते इत्यत्र गुणसन्निपात इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तेः एकवचनम् अस्ति, अर्थात् गुणानां समूहे। इन्दोः इत्यत्र इन्दु इति उकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः एकवचनम् अस्ति, अर्थात् चन्द्रस्य। अङ्कः इत्यत्र अङ्क इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति। कलङ्कः इत्यर्थः। किरणेषु इत्यत्र किरण इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तेः एकवचनम् अस्ति। रश्मिषु इत्यर्थः। इव इति अव्ययपदं सदृशम् इत्यर्थं बोधयति। निमज्जति इत्यत्र नि उपसर्गः मज् इति धातुः लट्लकारः प्रथमपुरुषः एकवचनं वर्तते। निमग्नं भवति इत्यर्थः। इदानीम् अस्य पद्यस्य भावम् अवगच्छामः। न जातम् अर्थात् न अभवत्। किं न जातम्? हिमं न जातम्। हिमं कीदृशं न जातम्? हिमं सौभाग्यलोपि न जातम्। कस्य हिमं सौभाग्यलोपि न जातम्? हिमालयस्य हिमं सौभाग्यलोपि न जातम्। पद्ये यस्य इति पदं कस्य कृते प्रयुक्तम्? पद्ये यस्य इति पदं हिमालयस्य कृते प्रयुक्तम्। कीदृशस्य हिमालयस्य हिमं सौभाग्यलोपि न जातम्? अनन्तरत्नप्रभवस्य हिमालयस्य हिमं सौभाग्यलोपि न जातम्। निमज्जति अर्थात् निमग्नं भवति। कः निमज्जति? दोषः निमज्जति। कति दोषाः निमज्जन्ति? एकः दोषः निमज्जति। एकः दोषः कथमिव निमज्जति? एकः दोषः कलङ्कः इव निमज्जति। कस्य एकः दोषः कलङ्कः इव निमज्जति? इन्दोः एकः दोषः कलङ्कः इव निमज्जति। कदा इन्दोः एकः दोषः कलङ्कः इव निमज्जति? गुणसन्निपाते इन्दोः एकः दोषः कलङ्कः इव निमज्जति। अधुना अस्य पद्यस्य भावार्थं जानीमः। हिमालये अनेकानि रत्नानि भवन्ति, परन्तु हिमालयः सर्वदा हिमेन आच्छादितः भवति। हिमालयस्य एषः एकः एव दोषः अस्ति, किन्तु तथा अपि हिमालयस्य सौन्दर्यं नष्टं न भवति, यतोहि अनेकेषु गुणेषु एकः दोषः नगण्यः भवति। यथा चन्द्रस्य प्रकाशः तस्य कलङ्कसदृशं दोषं नाशयति। इदानीं पद्यस्य हिन्द्यर्थं जानीमः। हिमालय पर अनेक दुर्लभ औषधियां और रत्न पाए जाते हैं, परंतु
हिमालय सदा बर्फ से ढका रहता है, यही उसका एकमात्र दोष है। तब भी हिमालय का सौंदर्य और शोभा नष्ट नहीं होती, क्योंकि अनेक गुणों की होने पर एक दोष गिना नहीं जाता। जैसे चंद्रमा की किरणें उसके कलंक को मिटा देती हैं। इदानीम् अस्य आङ्ग्लार्थं पश्यामः। The moon has spots, but the moon's rays ensure that the beauty of moon is not blemished. Similarly, snow which covers the Himalayas could not reduce the beauty of Himalayas, which is the source of countless precious objects. इदानीम् अग्रिमं पद्यं पठामः। आमेखलं सञ्चरतां घनानां छायामधः सानुगतां निषेव्य उद्वेजिता वृष्टिभिराश्रयन्ते शृङ्गाणि यस्या तपवन्ति सिद्धाः। आदौ अस्य पदच्छेदं कुर्मः। आमेखलं सञ्चरतां घनानां छायाम् अधः सानुगतां निषेव्य उद्वेजिताः वृष्टिभिः आश्रयन्ते शृङ्गाणि यस्य आतपवन्ति सिद्धाः। इदानीम् अस्य अन्वयं पश्यन्तु। आमेखलं सञ्चरतां घनानाम् अधः सानुगतां छायां निषेव्य वृष्टिभिः उद्वेजिताः सिद्धाः, यस्य हिमालयस्य आतपवन्ति शृङ्गाणि आश्रयन्ते। अधुना अस्य शब्दार्थान् पश्यामः। आमेखलम् इति अव्ययपदं मध्यभागं यावत् इत्यर्थं बोधयति। सञ्चरताम् इत्यत्र सञ्चरत् इति तकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः बहुवचनं वर्तते। विचरताम् इत्यर्थः। घनानाम् इत्यत्र घन इति अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः बहुवचनम् अस्ति। मेघानाम् इत्यर्थः। अधः इति अव्ययपदम् अस्ति, अर्थात् नीचैः। सानुगताम् इत्यत्र सानुगता इति आकारान्तस्त्रीलिङ्गशब्दः द्वितीया विभक्तेः एकवचनम् अस्ति, अर्थात् शृङ्गं प्राप्ताम्। छायाम् इत्यत्र छाया इति आकारान्तस्त्रीलिङ्गशब्दः द्वितीया विभक्तेः एकवचनम् अस्ति, अर्थात् प्रतिबिम्बम्। निषेव्य इति अव्ययपदम् अस्ति, अर्थात् सेवनं कृत्वा अथवा सुखं प्राप्य। वृष्टिभिः इत्यत्र वृष्टि इति इकारान्तस्त्रीलिङ्गशब्दः तृतीया विभक्तिः बहुवचनम् अस्ति। वर्षाभिः इत्यर्थः। उद्वेजिताः इत्यत्र उद्वेजित इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तेः बहुवचनम् अस्ति। व्याकुलाः इत्यर्थः। यस्य इत्यत्र यद् इति दकारान्तसर्वनामशब्दः पुल्लिङ्गं षष्ठी विभक्तिः एकवचनम् अस्ति, अर्थात् हिमालयस्य। सिद्धाः इत्यत्र सिद्ध इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तेः बहुवचनम् अस्ति, अर्थात् तपस्विनः। आतपवन्ति इत्यत्र आतपवत् इति तकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तेः बहुवचनम् अस्ति, अर्थात् आतपयुक्तानि। शृङ्गाणि इत्यत्र शृङ्ग इति अकारान्तनपुंसकलिङ्गशब्दः
द्वितीया विभक्तेः बहुवचनम् अस्ति। शिखराणि इत्यर्थः। आश्रयन्ते इत्यत्र आ उपसर्गः श्री धातुः लट्लकारः प्रथमपुरुषः एकवचनम् अस्ति। आश्रयं प्राप्नुवन्ति इत्यर्थः। अधुना प्रश्नोत्तराणां माध्यमेन पद्यस्य भावम् अवगच्छामः। आश्रयन्ते अर्थात् आश्रयं प्राप्नुवन्ति। के आश्रयन्ते? सिद्धाः आश्रयन्ते। सिद्धाः कानि आश्रयन्ते? सिद्धाः शृङ्गाणि अर्थात् शिखराणि आश्रयन्ते। कीदृशाः सिद्धाः शृङ्गाणि आश्रयन्ते? उद्वेजिताः अर्थात् व्याकुलाः सिद्धाः शृङ्गाणि आश्रयन्ते। काभिः उद्वेजिताः सिद्धाः शृङ्गाणि आश्रयन्ते? वृष्टिभिः उद्वेजिताः सिद्धाः शृङ्गाणि आश्रयन्ते। वृष्टिभिः उद्वेजिताः सिद्धाः कीदृशानि शृङ्गाणि आश्रयन्ते? वृष्टिभिः उद्वेजिताः सिद्धाः आतपवन्ति शृङ्गाणि आश्रयन्ते। किं कृत्वा वृष्टिभिः उद्वेजिताः सिद्धाः आतपवन्ति शृङ्गाणि आश्रयन्ति? निषेव्य वृष्टिभिः उद्वेजिताः सिद्धाः आतपवन्ति शृङ्गाणि आश्रयन्ते। कां निषेव्य वृष्टिभिः उद्वेजिताः सिद्धाः आतपवन्ति शृङ्गाणि आश्रयन्ते? छायां निषेव्य वृष्टिभिः उद्वेजिताः सिद्धाः आतपवन्ति शृङ्गाणि आश्रयन्ते। कीदृशीं छायां निषेव्य वृष्टिभिः उद्वेजिताः सिद्धाः आतपवन्ति शृङ्गाणि आश्रयन्ते? सानुगतां छायां निषेव्य वृष्टिभिः उद्वेजिताः सिद्धाः आतपवन्ति शृङ्गाणि आश्रयन्ते। केषां सानुगतां छायां निषेव्य वृष्टिभिः उद्वेजिताः सिद्धाः आतपवन्ति शृङ्गाणि आश्रयन्ते? घनानां सानुगतां छायां निषेव्य वृष्टिभिः उद्वेजिताः सिद्धाः आतपवन्ति शृङ्गाणि आश्रयन्ते। कीदृशानां घनानां सानुगतां छायां निषेव्य वृष्टिभिः उद्वेजिताः सिद्धाः आतपवन्ति शृङ्गाणि आश्रयन्ते? सञ्चरतां घनानां सानुगतां छायां निषेव्य वृष्टिभिः उद्वेजिताः सिद्धाः आतपवन्ति शृङ्गाणि आश्रयन्ते। कुत्र सञ्चरतां घनानां सानुगतां छायां निषेव्य वृष्टिभिः उद्वेजिताः सिद्धाः आतपवन्ति शृङ्गाणि आश्रयन्ते? आमेखलं सञ्चरतां घनानां सानुगतां छायां निषेव्य वृष्टिभिः उद्वेजिताः सिद्धाः आतपवन्ति शृङ्गाणि आश्रयन्ते इति। अधुना पद्यस्य भावम् अवगच्छामः। मेघाः हिमालयस्य मध्यभागं यावत् सञ्चरन्ति। तेषां छायायां तपस्विनः सुखम् अनुभवन्ति। वर्षायाः कारणात् ते सिद्धजनाः व्याकुलं भूत्वा तापयुक्तहिमालयस्य शिखराणाम् आश्रयं स्वीकुर्वन्ति। अधुना अस्य हिंदी भावं जानीमः। हिमालय के मध्य भाग तक रहने वाले बादलों की छाया में साधुगण आनंद का अनुभव करते हैं तथा वर्षा से व्याकुल होकर वे हिमालय की गर्म चोटियों का आश्रय लेते हैं। इदानीम् अस्य पद्यस्य आंग्लार्थं पश्यामः। Himalayas are so high that clouds could reach only
half of its height. So, whenever required, the sadhakas take rest under the clouds. And when it rains, they move to peaks and enjoy the sun's rays. अधुना अग्रिमं पद्यं पठामः. कपोलकण्डोः करिभिर्विनेतुम् विघट्टितानां सरलद्रुमाणाम् यत्र श्रुतक्षीरतया प्रसूतः सानूनिगन्धः सुरभीकरोति. अधुना अस्य पदच्छेदं कुर्मः. कपोलकण्डूः करिभिः विनेतुं विघट्टितानां सरलद्रुमाणां यत्र श्रुतक्षीरतया प्रसूतः सानूनि गन्धः सुरभीकरोति. अन्वयं पश्यन्तु. यत्र कपोलकण्डूः विनेतुं करिभिः विघट्टितानां सरलद्रुमाणां श्रुतक्षीरतया प्रसूतः गन्धः सानूनि सुरभीकरोति. इदानीम् अस्य पद्यस्य शब्दार्थान् जानीमः. यत्र इति अव्ययपदं यस्मिन् स्थाने इत्यर्थं बोधयति. कपोलकण्डूः इत्यत्र कपोलकण्डू इति ऊकारान्तस्त्रीलिङ्गशब्दः प्रथमा विभक्तिः एकवचनम् अस्ति. कपोलखर्जूः इत्यर्थः. विनेतुम् इत्यत्र वि उपसर्गः नी धातुः तुमुन् प्रत्ययः अस्ति. एतत् अव्ययपदं दूरं कर्तुम् इत्यर्थं बोधयति. करिभिः इत्यत्र करिन् इति नकारान्तपुल्लिङ्गशब्दः तृतीया विभक्तेः बहुवचनम् अस्ति. गजैः इत्यर्थः. विघट्टितानाम् इत्यत्र विघट्टित इति अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तिः बहुवचनं वर्तते. घर्षितानाम् इत्यर्थः. सरलद्रुमाणाम् इत्यत्र सरलद्रुम इति अकारान्तपुल्लिङ्गशब्दः षष्ठी विभक्तेः बहुवचनम् अस्ति. देवदारुवृक्षाणाम् इत्यर्थः. श्रुतक्षीरतया इत्यत्र श्रुतक्षीरता इति आकारान्तस्त्रीलिङ्गशब्दः तृतीया विभक्तिः एकवचनम् अस्ति. अर्थात् निर्गतदुग्धद्वारा. प्रसूतः इत्यत्र प्रसूत इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तेः एकवचनम् अस्ति. उत्पन्नः इत्यर्थः. गन्धः इत्यत्र गन्ध इति अकारान्तपुल्लिङ्गशब्दः प्रथमा विभक्तिः बहुवचनम् अस्ति. सुगन्धः अथवा सुरभिः इत्यर्थः. सानूनि इत्यत्र सानु इति उकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तेः बहुवचनम् अस्ति. अर्थात् पर्वतस्य शृङ्गाणि. सुरभीकरोति इत्यत्र सुरभि करोति इति पदद्वयं वर्तते. सुगन्धितं करोति इत्यर्थः. करोति इत्यत्र कृ धातुः लट्लकारः प्रथमपुरुषः एकवचनं वर्तते. विदधाति इत्यर्थः. इदानीम् अस्य पद्यस्य भावं जानीमः. सुरभीकरोति अर्थात् सुगन्धितं करोति. कः सुरभीकरोति? गन्धः सुरभीकरोति. कीदृशः गन्धः सुरभीकरोति? प्रसूतः अर्थात् निर्गतः गन्धः सुरभीकरोति. प्रसूतः गन्धः कानि सुरभीकरोति?
प्रसूतः गन्धः सानूनि अर्थात् शृङ्गाणि सुरभीकरोति। कया प्रसूतः गन्धः सानूनि सुरभीकरोति? श्रुतक्षीरतया प्रसूतः गन्धः सानूनि सुरभीकरोति। केषां श्रुतक्षीरतया प्रसूतः गन्धः सानूनि सुरभीकरोति? सरलद्रुमाणां श्रुतक्षीरतया प्रसूतः गन्धः सानूनि सुरभीकरोति। कीदृशानां सरलद्रुमाणां श्रुतक्षीरतया प्रसूतः गन्धः सानूनि सुरभीकरोति? विघट्टितानां सरलद्रुमाणां श्रुतक्षीरतया प्रसूतः गन्धः सानूनि सुरभीकरोति। किमर्थं विघट्टितानां सरलद्रुमाणां श्रुतक्षीरतया प्रसूतः गन्धः सानूनि सुरभीकरोति? कपोलकण्डूः विनेतुं विघट्टितानां सरलद्रुमाणां श्रुतक्षीरतया प्रसूतः गन्धः सानूनि सुरभीकरोति। कैः कपोलकण्डूः विनेतुं विघट्टितानां सरलद्रुमाणां श्रुतक्षीरतया प्रसूतः गन्धः सानूनि सुरभीकरोति? करीभिः अर्थात् गजैः कपोलकण्डूः विनेतुं विघट्टितानां सरलद्रुमाणां श्रुतक्षीरतया प्रसूतः गन्धः सानूनि सुरभीकरोति। साम्प्रतम् अस्य पद्यस्य भावार्थम् अवगच्छामः। गजैः स्वकपोलस्य कण्डूतिं निवारणार्थं देवदारुवृक्षाणां घर्षणं क्रियते। तेन निर्गतदुग्धेन उत्पद्यमानः गन्धः पर्वतराजहिमालयस्य शिखराणि सुगन्धितानि करोति। अधुना अस्य पद्यस्य हिन्द्यर्थं पश्यामः। हाथी अपने गालों के खुजली मिटाने के लिए देवदारू वृक्षों को रगड़ते हैं, जिससे उन वृक्षों से निकली दूध की गंध हिमालय के शिखरों को सुगंधित कर देती है। इदानीं अस्य आङ्ग्लार्थं पश्यामः। The elephants scratch their temples, meaning heads, against sarala trees, devataru vrikshaha, to remove the itching sensation. Because of this scratching, the juice of the trees ooze out. The pleasant fragrance of these juices fills the slopes and peaks of Himalayas. अधुना अग्रिमं पद्यं पठामः। दिवाकराद्रक्षतियो गुहासु लीनं दिवाभीतमिवान्धकारम् क्षुद्रेऽपि नूनं शरणं प्रपन्ने मम त्वमुच्चैः शिरसां सतीव। आदौ पदच्छेदं पश्यन्तु। दिवाकरात् रक्षति यः गुहासु लीनं दिवाभीतम् इव अन्धकारं क्षुद्रे अपि नूनं शरणं प्रपन्ने मम त्वं चैः शिरसां सति इव। इदानीम् अस्य पद्यस्य अन्वयं कुर्मः। यथा उच्चैः शिरसां शरणं प्रपन्ने क्षुद्रे सति अपि नूनं ममत्वम् इव अस्ति, तथैव यः हिमालयः दिवाभीतम् इव गुहासु लीनम् अन्धकारं दिवाकरात् रक्षति। अधुना अस्य पद्यस्य शब्दार्थान् पश्यन्तु। उच्चैः शिरसाम् इत्यत्र उच्चैः शिरस् इति सकारान्तनपुंसकलिङ्गशब्दः षष्ठी विभक्तिः
बहुवचनम् अस्ति, अर्थात् श्रेष्ठजनानाम्। शरणम् इत्यत्र शरण इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् आश्रयम्। प्रपन्ने इत्यत्र प्रपन्न इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति, अर्थात् आगते। क्षुद्रे इत्यत्र क्षुद्र इति अकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तेः एकवचनं वर्तते। अधमे अथवा असमर्थः अथवा असहायः इत्यर्थः। सति इत्यत्र सत् इति तकारान्तपुल्लिङ्गशब्दः सप्तमी विभक्तिः एकवचनम् अस्ति, अर्थात् होने पर इति हिन्द्याम्। अपि इति अव्ययपदम् अस्ति, भी इति हिन्द्यर्थः। नूनम् इति अव्ययपदम् अस्ति, निश्चयेन इत्यर्थः। ममत्वम् इत्यत्र ममत्व इति अकारान्तनपुंसकलिङ्गशब्दः द्वितीया विभक्तेः एकवचनं वर्तते, अर्थात् निजत्वम्। इव इति अव्ययपदं सदृशम् इत्यर्थं बोधयति। यः इत्यत्र यद् इति दकारान्तसर्वनामशब्दः पुल्लिङ्गं प्रथमा विभक्तेः एकवचनम् अस्ति, अर्थात् हिमालयः। दिवाभीतम् इत्यत्र दिवाभीत इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनं वर्तते, अर्थात् दिनात् भयभीतम्। इव इति अव्ययपदं सदृशम् इत्यर्थं बोधयति। गुहासु इत्यत्र गुहा इति आकारान्तस्त्रीलिङ्गशब्दः सप्तमी विभक्तिः बहुवचनम् अस्ति, कन्दरासु इत्यर्थः। लीनम् इत्यत्र लीन इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तेः एकवचनम् अस्ति, गुप्तम् अथवा गूढम् इत्यर्थः। अन्धकारम् इत्यत्र अन्धकार इति अकारान्तपुल्लिङ्गशब्दः द्वितीया विभक्तिः एकवचनम् अस्ति, अर्थात् तमः। दिवाकरात् इत्यत्र दिवाकर इति अकारान्तपुल्लिङ्गशब्दः पञ्चमी विभक्तेः एकवचनम् अस्ति, सूर्यात् इत्यर्थः। रक्षति इत्यत्र रक्ष धातुः लट्लकारः प्रथमपुरुषः एकवचनं वर्तते, रक्षणं करोति इत्यर्थः। अधुना प्रश्नोत्तराणां माध्यमेन पद्यस्य भावं जानीमः। रक्षति अर्थात् रक्षणं करोति। कः रक्षति? हिमालयः रक्षति। हिमालयः कं रक्षति? हिमालयः अन्धकारं रक्षति। हिमालयः कीदृशम् अन्धकारं रक्षति? हिमालयः लीनम् अन्धकारं रक्षति। हिमालयः लीनम् अन्धकारं कस्मात् रक्षति? हिमालयः लीनम् अन्धकारं दिवाकरात् रक्षति। हिमालयः कुत्र लीनम् अन्धकारं दिवाकरात् रक्षति? हिमालयः गुहासु लीनम् अन्धकारं दिवाकरात् रक्षति। भवति किं भवति? ममत्वं भवति। केषां ममत्वं भवति? उच्चैः शिरसाम् अर्थात् श्रेष्ठजनानां ममत्वं भवति। कदा उच्चैः शिरसां ममत्वं भवति? शरणम् आगते सति उच्चैः शिरसां ममत्वं भवति। कस्मिन् शरणम् आगते सति उच्चैः शिरसाम् अर्थात् श्रेष्ठजनानां ममत्वं भवति। क्षुद्रे शरणम् आगते सति उच्चैः शिरसां ममत्वं भवति। अधुना पद्यस्य भावं जानीमः। यथा श्रेष्ठजनाः
समीपम् आगतानां क्षुद्रजनानामपि रक्षणं कुर्वन्ति तथैव हिमालयोऽपि दिनात् भीतम् इव अन्धकारं स्वगुहासु सूर्यात् संरक्षति। अधुना अस्य पद्यस्य हिन्द्यर्थम् अवगच्छामः। जिस प्रकार शरण में आए हुए असमर्थ और असहाय क्षुद्र की भी रक्षा श्रेष्ठ जन करते हैं, ठीक उसी प्रकार हिमालय अपनी गुफाओं में दिन से डरे हुए अंधकार की रक्षा सूर्य से करता है। इदानीम् अस्य पद्यस्य आङ्ग्लार्थं जानीमः। Exalted persons, meaning great people, give protection even to bad people if the bad people take refuge in them. Himalayas also resemble great people. How? When the sun rises in the morning, sun is also called maker of the day. The darkness, frightened due to the sun, takes refuge in the caves of Himalayas. मित्राणि, एतावता अस्माभिः 13 पाठः पठितः। अग्रिमे पाठे पुनः मिलामः। धन्यवादः।